अभिवादये अहमस्मि गवीश द्विवेदी यत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। प्रधानमन्त्रिणः नरेन्द्रमोदिनः अध्यक्षतायां विहिते केन्द्रीयमन्त्रिमण्डलीयोपवेशने दिल्ल्याः कारविस्फोटप्रकरणे शोकप्रस्तावः पारितः। मृतकान् प्रति सर्वैः अभिव्यक्तं शोकसंवेदनम्। प्रधानमन्त्रिणः स्पष्टः सन्देशः, कथमपि त्यक्ताः न भवेयुः आक्रमणकारिणः। एलएनजेपी चिकित्सालयं प्राप्य व्रणितान् अमिलत् प्रधानमन्त्री। केन्द्रीयमन्त्रिमण्डलेन 6,25,000,कोटिरूप्यकात्मकं निर्यातसंवर्धनाभियानमस्ति अनुमतम्। हरितोर्जाक्षेत्रगतानां ग्रफाइट, सीजियम, रुबिडियम, जिर्कोनियम इत्येतेषां खनिजानां रॉयल्टी मितीनां पुनरीक्षणार्थमपि स्वीकृतिः। प्रधानमन्त्रिणं मुख्यमन्त्रिणं वा पदात् अपसारणपरं विधेयकम् आलक्ष्य संयुक्तसंसदीयसमितेः संघटनं। 30 दिनानि यावत् निगडने सति पदात् अपसारणपरं प्रावधानमस्ति संविधानसंशोधने। भाजपेति दलस्य सांसदः अपराजिता सारंगी इत्येषा भविष्यति समितेः अध्यक्षा। दिल्ल्यां जाते विस्फोटप्रकरणे विशिष्टः पदक्षेपः। फरीदाबाद नगरतः आप्तं संदिग्धैः आतङ्किभिः प्रयुक्तं रक्तवर्णीयम् इकोस्पोर्ट इत्याख्यं कार्यानं राष्ट्रियान्वेषणाभिकरणं समेत्य अनेकेषां राज्यानाम् आरक्षिभिः फरीदाबादस्थिते अल फलाह विश्वविद्यालये कृतम् अन्वेषणं। श्रीनगरे अपि अनेकेषु स्थानेषु समजायत अन्वीक्षणम्। प्रोजेक्ट चीता इति चित्रकाभियानान्तर्गतं बोत्स्वाना देशात् भारतम् आगच्छेयुः 8 चित्रकाः। देशयोः मिथः परस्परं सहमतिः। अद्य राष्ट्रपतिपदासीनायाः द्रौपदी मुर्मुवर्यायाः समक्षम् औपचारिकरूपेण चित्रकसमर्पणकार्यक्रमः। नवदिल्ल्याः रक्तदुर्गसमीपे अचिरात् एव जातं विस्फोटप्रकरणम् अभिलक्ष्य प्रधानमन्त्रिणः नरेन्द्रमोदिनः अध्यक्षतायां केन्द्रीयमन्त्रिमण्डलेन मृतान् निर्दोषान् प्रति गाढः शोकः अभिव्यक्तः। केन्द्रीयमन्त्री अश्विनी वैष्णवः संसूचितवान् यत् उपवेशनस्य अवधौ मन्त्रिमण्डलेन मिनटद्वयमितं कालं यावत् मौनं समाचर्य मृतकेभ्यः श्रद्धाञ्जलिः प्रदत्ता। मन्त्रिमण्डलेन एतस्मिन् अवधौ सम्बद्धाः प्रस्तावः अपि समुपस्थापितः। मन्त्रिमण्डलेन उक्तं, देशेन सर्वथा अप्रियम् आतङ्क्याक्रमणं दृष्टं, राष्ट्रविरोधिशक्तिद्वारा च एतत् कृतम्। एतस्मिन् हि आक्रमणे अनेके जनाः मृताः, नैके च व्रणिताः जाताः। मन्त्रिमण्डलेन पीडितपरिवारान् प्रति हृदयशोकसंवेदनम् अभिव्यक्तम् अथ व्रणितानां शीघ्रस्वास्थ्यलाभार्थं प्रार्थितम्। एतस्मिन् प्रसङ्गे चिकित्साकर्मिणाम् अथ साहाय्योद्धारदलानां त्वरितप्रयासाः मन्त्रिमण्डलेन प्रशस्ताः। केन्द्रीयमन्त्रिमण्डलेन च एतत् आतङ्क्याक्रमणं भृशं निन्दितम् अथ आतङ्कवादं विरुध्य शून्यसहिष्णुतापरा नीतिः पुनरपि सदृढं ख्यापिता। कैबिनेट की शुरुआत में एक रेजोल्यूशन पास हुआ जो मैं आपके सामने पढ़ के रखना चाहूँगा। The cabinet expressed its profound grief over the loss of lives in the terrorist incident involving a car explosion near the Red Fort in Delhi on the evening of 10th November 2025. The cabinet observed 2 minutes silence in honor of the innocent lives lost. एतेन सहैव प्रधानमन्त्रिणः नरेन्द्रमोदिनः अध्यक्षतायां केन्द्रीयमन्त्रिमण्डलेन एक्सपोर्ट प्रमोशन मिशन इत्येतस्मै अभियानाय अनुमतिः प्रदत्ता। एतस्य च संकल्पनम् ऐषमः अर्थसंकल्पनापत्रके उद्घोषितमासीत्, यस्य उद्देश्यं भारतस्य निर्यातपारिस्थितिकी तन्त्रस्य दृढीकरणमस्ति। नूतननिर्यातकेभ्यः श्रमप्रधानक्षेत्रेभ्यः च एतस्मै पदक्षेपाय 5 वर्षावधौ आहत्य 6,25,000,कोटिरूप्यकाणां विधानं कृतमस्ति। I'll first come to the export promotion mission. This is a very comprehensive mission which has been approved by the cabinet under the leadership of our Honorable Prime Minister
today. As you recall, in the previous budget, this announcement was made that one export promotion mission will be started. तो आज ये एक्सपोर्ट प्रमोशन मिशन स्टार्ट किया गया है। 25,060 करोड़ रुपए का इसका आउटले है, 6 साल की इसकी अवधि है और इसमें बहुत ही कॉम्प्रिहेंसिव तरीके से पूरे कंप्लीट एक्सपोर्ट की इकोसिस्टम को सपोर्ट करने का इसमें डिसीजन लिया गया है। एतेन सहैव केन्द्रीय मंत्रिमंडलेन उपवेशने हरितोर्जायै आवश्यकखनिजेभ्यः यथा ग्रेफाइट, सीजियम, रुबिडियम, जिर्कोनियम इत्येतेभ्यः रॉयल्टी मितीनां पुनरीक्षणमपि अनुमतम् अस्ति। प्रधानमंत्री नरेंद्र मोदी भूटान देशस्य यात्रां सम्पाद्य गतदिने स्वदेशं प्रत्यागतः। विमानपत्तनस्थलात् एव प्रधानमंत्री मोदी LNJP इत्याख्यं चिकित्सालयम् उपेत्य दिल्ली विस्फोटे व्रणितान् मिलितवान्। व्रणितानां शीघ्रं स्वास्थ्यकामनां कुर्वन् प्रधानमंत्री मोदी तेषां स्थितिविषये पृष्टवान्। व्रणितान् सम्मिल्य एक्स इत्याख्ये जनसञ्चारपटले असौ लिखितवान् यत् दिल्ल्यां जातेन विस्फोटकारणेन उपचर्यमाणान् व्रणितान् पीडितान् मेलितुं LNJP इत्याख्यं चिकित्सालयम् अहं गतवान्। समेषां शीघ्रं स्वास्थ्यलाभार्थं प्रार्थनां करोमि। षड्यन्त्रकारिणः कथमपि नैव त्यक्ष्यन्ते इति। तत्रैव प्रधानमंत्री नरेंद्र मोदी स्वीये 2 दिनात्मके भूटान यात्रायाः अन्तिमे अर्थात् गतदिने अनेकेषु महत्वपूर्णेषु कार्यक्रमेषु सहभागितां कृतवान्। एकतः यत्र प्रधानमंत्री मोदी कालचक्राभिषेक समारोहे सम्मिलितः अभवत्, तत्रैव असौ वैश्विक शांति प्रार्थना महोत्सवे पूजाम् अपि अनुष्ठितवान्। ततः परं प्रधानमंत्री नरेंद्र मोदी भूटान देशस्य नरेशं जिग्मे सिंगे वांगचुक इत्येतं सम्मिल्य द्विपक्षीयां वार्तां कृतवान्। अत्रान्तरे नेतृद्वयेन ऊर्जा, व्यापार, प्रविध्यन्तरिक्ष संपर्क सहयोगं समेत्य रणनीतिकक्षेत्रेषु चर्चा अपि विहिता। प्रतिनिधिमंडलेन सहकृता राष्ट्रपतिपदासीना द्रौपदी मुर्मुः बोत्स्वाना देशं सम्प्राप्ता। भारतेन बोत्स्वाना देशस्य सहायतार्थम् औषधानि अपि सम्प्रेषितानि सन्ति। तावत् राष्ट्रपतिपदासीना द्रौपदी मुर्मुः बोत्स्वाना देशस्य राष्ट्रपतिना ड्यूमा बोको इत्येतेन समं द्विपक्षीयेषु क्षेत्रीयेषु वैश्विकप्रकरणेषु च चर्चां कृतवती। अत्रान्तरे उभौ अपि देशयोः मध्ये व्यापार, निवेश, कृषि, शिक्षा, कौशल विकासादिषु क्षेत्रेषु सहयोग संवर्धनमुद्दिश्य सहमतिं प्रकटितवन्तौ। सममेव बोत्स्वाना देशाय गुणवत्तापूर्णानि भारतीय औषधानि प्रापयितुं सन्धिज्ञापनपत्रे हस्ताक्षराणि अपि समाचरितं गतानि। एतस्मिन् हि अवसरे राष्ट्रपतिवर्या कथितवती यत् भारत बोत्स्वाना देशौ लोकतान्त्रिकमूल्यानि अथ मिथः सम्मानाधारपरकान् सम्बन्धान् अग्रे नेतुं संकल्पितौ स्तः। तावत् बोत्स्वाना देशः अद्य राष्ट्रपतिपदासीनायाः द्रौपदी मुर्मुवर्यायाः उपस्थित्यां प्रोजेक्ट चीता इत्येतस्य अन्तर्गतम् आयोजयिष्यमाणे एकस्मिन् औपचारिके कार्यक्रमे 8 चित्रकान् भारतार्थं समर्पयेत्। एषा घोषणा राष्ट्रपतिपदासीनायाः द्रौपदी मुर्मुवर्यायाः अथ तदीय बोत्स्वाना समकक्षस्य डूमा बोको इत्येतस्य मध्ये जाते संयुक्तवार्ताहरसम्मेलनावधौ जाता। अवधेयं यत् प्रोजेक्ट चीता इत्येषः एकः अद्भुतः उपक्रमः अस्ति, यस्य उद्देश्यं वर्षदशकानाम् अनन्तरं चित्रकाणां भारते पुनः समानयनम् अस्ति इति। 63 संविधान संशोधन विधेयकस्य समीक्षायै संसदा 31 सदस्यात्मिकी जेपीसी इत्याख्या संयुक्त संसदीय समितिः संघटिता अस्ति। एतस्याः समितेः अध्यक्षा भाजपेति दलस्य सांसदपदासीना अपराजिता षडंगी इत्येषा अस्ति। ध्येयं यत् यदि कश्चन प्रधानमंत्री, मुख्यमंत्री, अन्यः कश्चन मंत्री वा गभीरारोपेषु 30 दिनेभ्यः अपि अधिकं कालं यावत् निगडितः भवेत् चेत् पदात् अपसारणपराणां विधिगतानां प्रावधानानाम् एषा समितिः समीक्षां कुर्यात्। एतस्यां समित्यां लोकसभायाः 21 अथ राज्यसभायाः 10 सदस्याः सम्मिलिताः सन्ति।
केंद्रीय स्वास्थ्य परिवार कल्याण मंत्री जेपी नड्डा मिस्र देशे ऐषमः जनसंख्या स्वास्थ्य विकासम् अभिलक्ष्य आयोजितं वैश्विक कांग्रेस इति सम्मेलनं संबोधितवान्। सामाजिके सञ्जालपटले कार्यक्रमस्य छायाचित्राणि संविभाजयन् स्वास्थ्यमन्त्री लिखितवान् यत् सार्वभौमिकस्वास्थ्यविषये भारतस्य प्रगतिम् अभिलक्ष्य चर्चां कृतवान्। सर्वेभ्यः स्वास्थ्यसेवा सुविधा सारल्येन प्राप्नुयात् वयमेतदर्थं प्रयतामहे। जेपी नड्डा इतोपि लिखितवान् यत् स्वस्थ भविष्यं भवेत् एतदर्थं वयं भारत मिश्र स्वास्थ्य सेवा सहभागितां सुदृढयितुं प्रतिबद्धाः स्मः। विदेश मंत्री डॉक्टर एस जयशंकरः कैनेडा देशे आयोजितात् G7 विदेशमन्त्रिणां मन्त्रणायां सहभागितां कृतवान्। एतस्याः मन्त्रणायाः पृथक् विदेशमन्त्री तत्र यूक्रेन सऊदी अरब देशयोः समकक्षीयैः समं मन्त्रणां कृतवान्। अत्रान्तरे सद्यजातेषु घटनाक्रमेषु अथ परस्परं हितपरेषु क्षेत्रीयप्रकरणेषु अपि चर्चा तत्र समाचरितं गता। केंद्रीय वित्तमंत्री पदासीना निर्मला सीतारामन वर्या गतदिने नवदिल्ल्याम् आगामि वित्तसंकल्पपरं सत्रायोजनपूर्वं सूक्ष्म लघु मध्यमोद्यम क्षेत्राणां हितधारकैः समं परामर्शोपवेशनं कृतवती। एतस्मिन् उपवेशने केंद्रीय वित्त राज्यमंत्री पंकज चौधरी, आर्थिक प्रकरणानां विभागसचिवः अथ सूक्ष्म लघु मध्यमोद्यम मन्त्रालयस्य वरिष्ठाधिकारिणः अपि उपस्थिताः आसन्। एतत् उपवेशनं वार्षिकार्थसङ्कल्पसत्रम् अभिलक्ष्य परामर्शचर्चाप्रक्रियायाः भागत्वेन अस्ति, यत्र हितधारकानाम् आवश्यकताविषये सविस्तरं चर्चा जाता। उत्तरप्रदेश प्रशासनं धार्मिकस्थलानां विकासाय सततं कार्यं करोति। एतस्मिन् क्रमे वाराणसी नगरे गंगा-गोमत्याः संगमतटे मार्कण्डेय महादेवस्य दर्शनार्थं प्रभूतसंख्यायां श्रद्धालवः गच्छन्तः सन्ति। अत्रान्तरे श्रद्धालूनां सुविधायै गंगायाः गोमत्याः संगमस्थलस्य स्वच्छतायै सौन्दर्यीकरणं च अभिलक्ष्य सजवम् अवधानं प्रदीयमानमस्ति। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।